श्री दक्षिणामूर्ति सहस्रनाम स्तोत्रम्। अस्य श्री दक्षिणामूर्ति सहस्रनाम स्तोत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः। श्री दक्षिणामूर्तिर्देवता ओम बीजम् स्वाहा शक्तिः नमः कीलकम्। श्री मेधा दक्षिणामूर्ति प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् सिद्धिर्तोय निधेर्मध्ये रत्नग्रैवे मनोरमे कदम्बवनिगा मध्ये श्रीमद्वटतरोरथः। आसीनमाद्यं पुरुषम् आदिमध्यान्तवर्जितम् शुद्धस्फटिकगो क्षीरशरत्पूर्णेन्दुसन्निभम् दक्षिणे चाक्षमालां च वह्निं वै वामहस्तके जटामण्डलसंलग्नशीतां शुकरमण्डितम् नागहारधरं चारु कङ्कणैः कटिसूत्रकैः विराजमानं वृषभं व्याघ्रचर्मांबरावृतं चिन्तामणिर्महाबृन्दैः कल्पकैः कामधेनुभिः चतुष्षष्टिकला विद्या मूर्तिभिश्रुतिमस्तकैः रत्नसिंहासने साधुद्वीपिचर्मसमायुते तत्राष्टदलपद्मस्य कर्णिकायां सुशोभने वीरासने समासीनं लंबदक्षपदाम्बुजं ज्ञानमुद्रां पुस्तकं वा वराभीतिधरं हरं पादमूलसमाक्रांतमहापस्मारवैभवं रुद्राक्षमालाभरणभूषितं भूतिभासुरं गजचर्मोत्तरीयं च मंदस्मितमुखाम्बुजं सिद्धवृन्दैर्योगिवृन्दैर्मुनिवृन्दैर्निषेवितम् आराध्यमानवृषभमग्नीन्दुरविलोचनम् पूरयन्तं कृपादृष्ट्या पुमर्थानाश्रिते जने एवं विभावयेदीशं सर्वविद्याकलानिधिं देवदेवो महादेवो देवानामपि देशिकः दक्षिणामूर्तिरीशानो दयापूरितदिङ्मुखः कैलासशिखरोत्तुङ्गकमनीयनिजाकृतिः वटद्रुमतटी दिव्यकनकासनसंस्थितः कटीतटपटीभूतकरिचर्मोज्ज्वलाकृतिः पाटीरपाण्डुराकारपरिपूर्णसुधाधिपः जटाकोटीरकटितसुधाकरसुधाप्लुतः पश्यल्ललाटसुभगसुन्दरभ्रूविलासवान् कटाक्षसरणी निर्यत्करुणापूर्णलोचनः कर्णोलोलतटिद्वर्णकुण्डलोज्ज्वलकण्ठभूः तिलत्प्रसूनसङ्काशनासिकातटभासुरः मन्दस्मितस्फुरन्मुग्धमहनीयमुखाम्बुजः कुन्दकुड्मलसंस्पर्धिदन्तपङ्क्तिविराजितः सिन्दूरारुणसुस्निग्धकोमलाधरपल्लवः शङ्काटोपगळदिव्यगळवैभवमञ्जुळः करकन्दलितज्ञानमुद्रा रुद्राक्षमालिकः अन्यहस्ततलन्यस्तवीणापुस्तोल्लसद्वपुः विशालरुचिरोरस्कवलिमत्पल्लवोदरः बृहत्कटिनितम्बाट्यपीपरोरुद्वयान्वितः जङ्गाविजिततूनीरतुङ्गगुल्पयुगोज्ज्वलः मृदुपाटलपादाब्जचन्द्राभणगदीधितिः अपसव्योरुविन्यस्तसव्यपादसरोरुहः घोरापस्मारनिक्षिप्तधीरदक्षपदाम्बुजः सनकादिमुनिध्येयसर्वाभरणभूषितः दिव्यचन्दनलिप्ताङ्गचारुहासपरिष्कृतः कर्पूरधवलाकारकन्दर्पशतसुन्दरः कात्यायनी प्रेमनिधिर्करुणारसवारिधिः
कामितार्थप्रद श्रीमत्कमलावल्लभप्रियः कटाक्षितात्मविज्ञानकैवल्यानन्दकन्दलः मन्दहाससमानेन्दुश्चिन्नाज्ञानतमस्थितिः संसारानलसन्तप्तजनतामृतसागरः गम्भीरहृदयाम्बोजनभोमणिनिभाकृतिः निशाकरकराकारवशीकृतजगत्त्रयः तापसाराध्यपादाब्जतरुणानन्दविग्रहः भूतिभूषितसर्वाङ्गो भूताधिपतिरीश्वरः वदनेन्दुस्मितज्योत्स्नानिलीनत्रिपुराकृतिः तापत्रयतमोभानुपापारण्यदवानलः संसारसागरोद्धर्ता हंसार्ग्योपास्य विग्रहः ललाटहुतबुग्धग्धमनोभवशुभाकृतिः तुच्छीकृतजगज्जालस्तुषारकरशीतलः अस्तदङ्गतसंस्तेच्चो निस्तुलानन्दमन्दरः धीरोदात्तगुणादार उदारवरवैभवः अपारकरुणामूर्तिरज्ञानध्वान्तभास्करः भक्तमानसहंसार्ग्यो भवामयभिषक्तमः योगीन्द्रपूज्यपादाब्जो योगपट्ठोल्लसत्कटिः शुद्धस्फटिकसङ्काशो बद्धबन्नकभूषणः नानामुनिसमाकीर्णो नासाग्रण्यस्तलोचनः वेदवेद्यैकसंवेद्यो नादध्यानपरायणः धराधरेन्दुरानन्दसन्तोषरससागरः द्वैतबृन्दविमोघान्त्यपराकृतदृगद्भुतः प्रत्यगात्मा परं ज्योतिः पुराणः परमेश्वरः प्रपञ्चोपशमः प्राज्ञः पुण्यकीर्तिः पुरातनः सर्वाधिष्ठानसन्मात्रस्वात्मबन्धहरोहरः सर्वप्रेमनिजाहासः सर्वानुग्रहकृच्छिवः सर्वेन्द्रियगुणाभासः सर्वभूतगुणाश्रयः सच्चिदानन्दपूर्णात्मा स्वेमहिम्नि प्रतिष्ठितः सर्वभूतान्तरः साक्षी सर्वज्ञः सर्वकामदः सनकादिमहायोगिसमाराधितपादुकः आदिदेवोदयासिन्धुशिक्षितासुरविग्रहः यक्षकिन्नरगन्धर्वस्तूयमानात्मवैभवः ब्रह्मादिदेवविनुतो योगमायानियोजकः शिवयोगी शिवानन्दः शिवभक्तसमुद्धरः वेदान्तसारसन्दोहः सर्वसत्त्वावलम्बनः वटमूलाश्रयो वाग्मी मान्यो मलयजप्रियः सुशीलो वाञ्छितार्थज्ञः प्रसन्नवदने क्षणः नृत्तगीतकलाभिज्ञः कर्मवित्कर्ममोचकः कर्मसाक्षी कर्ममयः कर्मणां च फलप्रदः ज्ञानदाता सदाचारः सर्वो भद्रवमोचकः अनाथनाथो भगवान् आश्रितामरपादपः वरप्रदः प्रकाशात्मा सर्वभूतहिते रतः व्याघ्रचर्मासनासीन आदिकर्ता महेश्वरः सुविक्रमः सर्वगतो विशिष्टजनवत्सलः चिन्ताशोकप्रशमनो जगदानन्दकारकः रश्मिमान् भुवनेशश्च देवासुरसुपूजितः मृत्युञ्जयो व्योमकेशः षट्त्रिंशत्तत्त्वसङ्ग्रहः अज्ञातसम्भवो भिक्षुरद्वितीयो दिगम्बरः समस्तदेवतामूर्तिः सोमसूर्याग्निलोचनः सर्वसाम्राज्यनिपुणो धर्ममार्गप्रवर्तकः विश्वाधिकः पशुपतिः पशुपाशविमोचकः अष्टमूर्तिर्दीप्तमूर्तिर्नामोच्चारणमुक्तिदः सहस्रादित्यसङ्काशः सदा षोडशवार्षिकः दिव्यकेळीसमायुक्तो दिव्यमाल्याम्बरावृतः
अनर्घरत्न संपूर्णो मल्लिका कुसुम प्रियः तप्तचामीकराकारो जितदावानलाकृतिः निरंजनो निर्विकारो निजावासो निराकृतिः जगद्गुरुर्जगद्धर्ता जगदीशो जगत्पतिः कामहंता काममूर्तिः कल्याणवृषभाहनः गंगाधरो महादेवो दीनबंध विमोचकः दूर्जटिः खंडपरशुः सद्गुणो गिरिजासकः अव्ययो भूतसेनेशः पापघ्नः पुण्यदायकः उपदेष्टा दृढप्रज्ञो रुद्रो रोगविनाशनः नित्यानन्दो निराधारो हरो देवशिखामणिः प्रणतार्तिहरः सोमः सान्द्रानन्दो महामतिः आश्चर्यवैभवो देवः संसारार्णवतारकः यज्ञेषु राजराजेषु भस्मरुद्राक्षलाञ्छनः अनन्तस्तारकस्तानुः सर्वविद्येश्वरो हरिः विश्वरूपो विरूपाक्षः प्रभुः परिभृडो दृढः भव्योजितारिषड्वर्गो महोदारो विशाशनः सुकीर्तिनादिपुरुषो जरामरणवर्जितः प्रमाणभूतो दुर्ज्ञेयः पुण्यः परपुरं जयः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः सुखदः कारणं कर्ता भवबन्धविमोचकः अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः पुरुषशाश्वतो योगी व्यक्ता व्यक्तः सनातनः चराचरात्मा सूक्ष्मात्मा विश्वकर्मा तमोपहृत् भुजङ्गभूषणो वर्गः तरुणः करुणालयः अणिमादिगुणोपेतो लोकवश्य विदायकः योगपट्ठधरो मुक्तो मुक्तानां परमागतिः गुरुरूपधर श्रीमत्परमानन्दसागरः सहस्रबाहुः सर्वेशः सहस्रावयवान्वितः सहस्रमूर्धा सर्वात्मा सहस्राक्षः सहस्रपात् निराभासः सूक्ष्मतनुर्हृदि ज्ञातः परात्परः सर्वात्मकः सर्वसाक्षी निःसङ्गो निरुपद्रवः निष्कलः सकलाध्यक्षश्चिन्मयस्तमसः प्रभुः ज्ञानवैराग्यसम्पन्नो योगानन्दमयः शिवः शाश्वतैश्वर्यसम्पूर्णो महायोगीश्वरेश्वरः सहस्रशक्तिसंयुक्तः पुण्यकायो दुरासदः तारकब्रह्मसम्पूर्णस्तपस्विजनसंवृतः विदीन्द्रामरसम्पूज्य ज्योतिषां ज्योतिरुत्तमः निरक्षरो निरालम्बः स्वात्मा रामो विकर्तनः निरवद्यो निरातङ्गो भीमो भीमपराक्रमः वीरभद्रः पुरारातिर्जलन्धरशिरोहरः अन्तकासुरसंहर्ता भगनेत्रपि तद्बुधः विश्वग्रासो धर्मशत्रुः ब्रह्मज्ञानैकमन्तरः अग्रेसरस्तीर्थभूतस्थितभस्मावकुण्ठनः अकुण्ठमेधा श्रीकण्ठो वैकुण्ठपरमप्रियः ललाटोज्ज्वलनेत्राब्जस्तुषारकरशेखरः गजासुरशिरश्चेत्ता गङ्गोद्भासितमूर्धजः कल्याणाचलकोदण्डः कमलापतिसायगः वारांशेवधितूणीरः सरोजासनसारथिः त्रयीतुरङ्गसङ्क्रान्तो वासुकिज्या विराजितः रवीन्दुशरणाचारिधराधर विराजितः त्रय्यन्तप्रग्रहोदारचारुकण्ठारवोज्ज्वलः उत्तानपर्वलोमाढ्यो लीलाविजितमन्मथः जातुप्रपन्नजनता जीवनोपायनोत्सुकः संसारार्णवनिर्मग्नसमुत्तरणपण्डितः मदद्विरदधिक्कारिगतिमञ्जुळवैभवः
मत्तकोकिलमाधुर्यरसनिर्भरगीर्णकः कैवल्योदधिकल्लोललीलाताण्डवपण्डितः विष्णुर्जिष्णुर्वासुदेवः प्रभविष्णुः पुरातनः वर्धिष्णुर्वरदो वैद्यो हरिर्नारायणोच्युतः अज्ञानवनदावाग्निर्प्रज्ञाप्रासादभूपतिः सर्पभूषित सर्वांगः कर्पूरोज्ज्वलिताकृतिः अनादिमध्य निधनो गिरीशो गिरिजापतिः वीतरागो विनीतात्मा तपस्वी भूतपावनः देवासुरगुरुध्येयो देवासुरनमस्कृतिः देवाधिदेवो देवर्षिर्देवासुरवरप्रदः सर्वदेवमयो चिन्त्यो देवात्मा चात्मसंभवः निर्लोभो निष्प्रपञ्चात्मा निर्विघ्नो विघ्ननाशकः एकज्योतिर्निरातंको व्याप्तमूर्तिरणाकुलः निरवद्यपदोपाधिर्विद्याराशिरनुत्तमः नित्यानन्दस्सुराध्यक्षो निःसङ्कल्पो निरञ्जनः निष्कलंको निराकारो निष्प्रपञ्चो निरामयः विद्याधरो वियत्केशो मार्कण्डेयवरप्रदः भैरवो भैरवीनाथः कामदः कमलासनः वेदवेद्यः सुरानन्दो रसज्योतिः प्रभाकरः चूडामणिः सुराधीशो यज्ञकेयो हरिप्रियः निर्लेभो नीतिमान् सूत्री श्रीहालाहलसुन्दरः धर्मदक्षो महाराज किरीटी वन्दितो गुहः माधवो यामिनीनाथः शम्भरः शबरीप्रियः सङ्गीतवेत्ता लोकज्ञः शान्तः कलशसम्भवः ब्रह्मण्यो वरदो नित्यः शूली गुरुवरो हरः मार्ताण्डपुण्डरीकाक्षो लोकनायकविक्रमः मुकुन्दार्च्यो वैद्यनाथः पुरन्दरवरप्रदः भाषाविहीनो भाषाज्ञो विघ्नेशो विघ्ननाशनः किन्नरेशो बृहद्भानुः श्रीनिवासः कपालभृत् विजयो भूतभावज्ञो भीमसेनो दिवाकरः द्विजप्रियो वसिष्ठेशः सर्वमार्गप्रवर्तकः ओषधीशो वामदेवो गोविन्दो नीललोहितः षडर्तनयन श्रीमन्महादेवो वृषध्वजः कर्पूरदीपिकालोलः कर्पूररसचर्चितः अव्याजकरुणामूर्तित्यागराजः क्षपाकरः आश्चर्यविग्रहः सूक्ष्मसिक्तेशस्वर्णभैरवः देवराजः कृपासिन्धुरद्वयोमितविक्रमः निर्भेदो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् निरपायो निरासङ्गो निःशब्दो निरुपाधिकः भवः सर्वेश्वरस्वामी भवभीतिविभञ्जनः दारिद्र्यतृणकूटाग्निर्दारिद्रासुरसन्ततिः मुक्तिदो मुदितो कुब्जो धार्मिको भक्तवत्सलः अभ्यासादिशयज्ञेयश्चन्द्रमौळिः कलाधरः महाबलो महावीर्यो विभुश्रेषः शुभप्रदः सिद्धः पुराणपुरुषो रणमण्डलभैरवः सद्यो जातो वटारण्यवासी पुरुषवल्लभः हरिकेशो महात्राता नीलग्रीवः सुमङ्गलः हिरण्यबाहुस्तीक्ष्णांशुः कामेशः सोमविग्रहः सर्वात्मा सर्वकर्ता च ताण्डवो मुण्डमालिकः अग्रगण्यः सुगम्भीरो देशिको वैदिकोत्तमः प्रसन्नदेववागीशचिन्तातिमिरभास्करः गौरीपतिस्तुङ्गमौळिर्मकराजो महाकविः श्रीधरः सर्वसिद्धेशो विश्वनाथो दयानिधिः
अन्तर्मुखो बहिर्दृष्टिः सिद्धवेटमनोहरः कृत्तिवासाः कृपासिन्धुर्मन्त्रसिन्धो मतिप्रदः महोत्कृष्टः पुण्यकरो जगत्साक्षी सदाशिवः महाक्रतुर्महायज्वा विश्वकर्मा तपोनिधिः छन्दोमयो महाज्ञानी सर्वज्ञो देववन्दितः सार्वभौमः सदानन्दः करुणामृतवारिधिः कालकालः कलिध्वंसी जरामरणनाशकः शितिकण्ठश्चिदानन्दो योगिनी गणसेवितः चण्डीशः सुखसंवेद्यः पुण्यश्लोको दिवस्पतिः स्थायी सकलतत्त्वात्मा सदा सेवकवर्धनः रोहिता स्वः क्षमारूपी तप्तचामीकरप्रभः त्र्यम्बकेशो वररुचिर्देवदेवश्चतुर्भुजः विश्वम्भरो विचित्राङ्गो विदाता पुरशासनः सुब्रह्मण्यो जगत्स्वामी रोहिताक्षशिवोत्तमः नक्षत्रमालाभरणो मखवान् अघनाशनः विधिकर्ता विधानज्ञः प्रदानपुरुषेश्वरः चिन्तामणिः सुरगुरुर्ध्येयो नीराजनप्रियः गोविन्दो राजराजेशो बहुपुष्पार्चनप्रियः सर्वानन्दो दयारूपी शैलजा सुमनोहरः सुविक्रमः सर्वगतो हेतुसाधनवर्जितः वृषाङ्गो रमणीयाङ्कः सदङ्घ्रिः सामपारगः मन्त्रात्मा कोटिकन्तर्भसौन्दर्यरसवारिधिः यज्ञेशो यज्ञपुरुषः सृष्टिस्थित्यन्धकारणम् परहंसैकजिज्ञास्य स्वप्रकाशस्वरूपवान् मुनिमृग्यो देवमृग्यो मृगहस्तो मृगेश्वरः मृगेन्द्रचर्मवसनो नरसिंहनिपातनः मुनिवन्द्यो मुनिश्रेष्ठो मुनिवृन्दनिषेवितः दुष्टमृत्युरदुष्टेहो मृत्युः मृत्युपूजितः अव्यक्तोऽम्बुजजन्मादिकोटिकोटिसुपूजितः लिङ्गमूर्तिरलिङ्गात्मा लिङ्गात्मा लिङ्गविग्रहः यजुर्मूर्तिः साममूर्तिर्ऋङ्मूर्तिर्मूर्तिवर्जितः विश्वेशो गजचर्मैकचेलाञ्जितकटीतटः पावनान्देवसत्योगी जनसार्धसुधाकरः अनन्तसोमसूर्याग्निमण्डलप्रतिमप्रभः चिन्ताशोकप्रशमनः सर्वविद्याविशारदः भक्तविज्ञप्तिसन्धाता कर्ता गिरिवराकृतिः ज्ञानप्रदो मनोवासः क्षेम्यो मोहविनाशनः सुरोत्तमश्चित्रभानुः सदा वैभवतत्परः सुहृदग्रेसरसिद्धज्ञानमुद्रो गणाधिपः आगमश्चर्मवसनो वाञ्छितार्थफलप्रदः अन्तर्हितो समानश्च देवसिंहासनाधिपः विवादहन्ता सर्वात्मा कालः कालविवर्जितः विश्वातीतो विश्वकर्ता विश्वेशो विश्वकारणम् योगिध्येयो योगनिष्ठो योगात्मा योगवित्तमः ओङ्काररूपो भगवान् बिन्दुनादमयः शिवः चतुर्मुखादिसंस्तुत्यश्चतुर्वर्गफलप्रदः सह्याचलगुहावासः साक्षान्मोक्षरसामृतः दक्षाद्वरः समुच्छेत्ता पक्षपातविवर्जितः ओङ्कारवाचकः शम्भुः शङ्करः शशिशीतलः पङ्कजासनसंसेव्यः किङ्करामरवत्सलः नतदौर्भाग्यधूलाग्निः कृतगौतुकमङ्गलः त्रिलोकमोहनश्रीमन्त्रिपुण्ड्राङ्कितमस्तकः क्रौञ्चारिजनकः श्रीमद्गणनाथसुधान्वितः
अद्भुतानंद वरदो परिच्छिन्नात्म वैभव इष्टापूर्त प्रिय शर्व एक वीर प्रियं वदहा ऊहा भोग विनिर्मुक्त ओंकारेश्वर पूजिता रुद्राक्ष वक्षा रुद्राक्ष रूपो रुद्राक्ष पक्षकः भुजगेन्द्रल सत्कंठो भुजंगाभरण प्रियः कल्याण रूपः कल्याण कल्याण गुण संश्रयः सुंदर ब्रू सुनयन सुललाट सुगंधरः विद्वज्जनाश्रयो विद्वज्जनस्तव्य पराक्रमः विनीतवत्सलो नीतिस्वरूपो नीतिसंश्रयः अतिरागी वीतरागी रागहेतुर्विरागवित् रागहारागशमनो रागदो रागिरागवत् मनोन्मनो मनोरूपो बलप्रमथनो बलः विद्याकरो महाविद्यो विद्या विद्या विशारदः वसंतकृत् वसंतात्मा वसंतेशो वसंतदः प्रावृट्कृत् प्रावृडाकारः प्रावृट्काल प्रवर्तकः शरन्नातः शरत्कालनाशकः शरदाश्रयः कुन्दमन्दार पुष्पौघलसत्वायुनिषेवितः दिव्यदेह प्रभाकूड संदीपित दिगंधरः देवासुर गुरुस्तव्यो देवासुर नमस्कृतः वामांग भाग विलसत् श्यामला वीक्षण प्रियः कीर्त्याधारः कीर्तिकरः कीर्ति हेतुर हेतुकः शरणागत दीनार्ति परित्राण परायणः महाप्रेतासनासीनो जित सर्वपितामहः मुक्ताधाम परीतांगो नानागान विशारदः विष्णु ब्रह्मादि वंद्यांघ्रिर्नाना देशैकनायकः धीरोदात्तो महाधीरो धैर्यदो धैर्यवर्धकः विज्ञानमय आनंदमय प्राणमयोऽन्ततः भवाप्तिधरणोपायः कविर्दुःस्वप्ननाशनः गौरी विलास सदनः पिशाचानुचरावृतः दक्षिणा प्रेम संतुष्टो दारिद्र्यबडभानलः अद्भुतानंद संग्रामो डक्का वादन तत्परः प्राच्यात्मा दक्षिणाकारः प्रतीच्यात्मोत्तराकृतिः ऊर्ध्वाद्यन्यदिगाकारो मर्मज्ञः सर्वशिक्षकः युगावहो युगादीशो युगात्मा युगनायकः जंगमस्थावराकारः कैलासशिखरप्रियः हस्तराजत्पुण्डरीकः पुण्डरीकनिभेक्षणः लीलाविडम्बितवपुर्भक्तमानसमण्डितः बृन्दारकप्रियतमो बृन्दारकपरार्चितः नानाविधानेकरत्नलसत्कुण्डलमण्डितः निस्सीममहिमानित्यलीलाविग्रहरूपधृत् चन्दनद्रवतिक्ताङ्गश्चाम्बेयकुसुमार्चितः समस्तभक्तसुगदः परमाणुर्महाह्रदः अलौकिको दुष्प्रदर्शः कपिलः कालकन्धरः कर्पूरगौरः कुशलः सत्यसन्धो जितेन्द्रियः शाश्वतैश्वर्यविभवः पोषकः सुसमाहितः महर्षिनादितो ब्रह्मयोनिः सर्वोत्तमोत्तमः भूमिभारार्तिसंहर्ता षडूर्मिरहितो मृडः त्रिविष्टपेश्वरः सर्वहृदयाम्बुजमध्यकः सहस्रदलपद्मत्तः सर्ववर्णोपशोभितः पुण्यमूर्तिः पुण्यलभ्यः पुण्यश्रवणकीर्तनः सूर्यमण्डलमध्यस्थश्चन्द्रमण्डलमध्यकः सद्भक्तध्याननिगळशरणागतपालकः श्वेतातपत्ररुचिरश्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः
मामोदो मोदजनक सर्पराजोत्तरीयकः कपालीको विदसिद्धकान्ति संवलिताननः सर्वसद्गुरु संसेव्यो दिव्यचंदन चर्चितः विलासिनी कृतोल्लास इच्छा शक्ति निषेवितः अनंतानंद सुखदो नंदन श्री निकेतनः अमृताब्धिकृतावासो नित्यक्लीभो निरामयः अनपायो नन्ददृष्टिरप्रमेयो जरोमरः तमो मोह प्रतिहतिरप्रतर्क्यो मृतोक्षरः अमोघ बुद्धिराधार आधाराधेय वर्जितः ईशनात्रय निर्मुक्त इहामुत्र विवर्जितः ऋग्यजुस्साम नयनो बुद्धि सिद्धि समृद्धितः औदार्य निधिरापूर्ण ऐहिका मुष्मिक प्रदः शुद्ध सन्मात्र संविद्धि स्वरूप सुख विग्रहः दर्शन प्रथमाभासो दृष्टि दृश्य विवर्जितः अग्रगण्यो चिन्त्य रूपः कलिकल्मष नाशनः विमर्शरूपो विमलो नित्यरूपो निराश्रयः नित्यशुद्धो नित्यबुद्ध नित्यमुक्तो पराकृतः मैत्र्यादिवासनालभ्यो महाप्रलयसंस्थितः महाकैलासनिलयः प्रज्ञानघनविग्रहः श्रीमान् व्याघ्रपुरावासो भुक्तिमुक्तिप्रदायकः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो विद्यासिंहासनप्रभुः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः दिक्कालाद्यनवच्छिन्नः सहजानन्दसागरः प्रकृतिप्राकृताधीतो विज्ञानैकरसाकृतिः निःशङ्कमतिदूरस्तश्चैत्यचेतनचिन्तनः तारकानां हृदस्तन्तस्तारकस्तारकान्धकः ध्यानैकप्रकटोऽध्येयो ध्यानी ध्यानविभूषणः परं व्योम परं धाम परमात्मा परं पदं पूर्णानन्दसदानन्दो नादमध्यप्रतिष्ठितः प्रमा विपर्ययातीतः प्राणताज्ञाननाशकः बाणार्चिताङ्घ्रिर्बहुधो बालकेळिकुतूहली ब्रह्मरूपी ब्रह्मपदं ब्रह्मविद्ब्राह्मणप्रियः ब्रूक्षेपदत्तलक्ष्मीको भ्रोमद्यध्यानलक्षितः यशस्करो रत्नगर्भो महाराज्यसुखप्रदः शब्दब्रह्माशमप्राप्यो लाभकृल्लोकविश्रुतः शास्ताशिवात्रिनिलयः शरण्यो याजकप्रियः संसारवैद्यः सर्वज्ञः सभेषज विभेषजः मनोवचोभिरग्राक्यः पञ्चकोशविलक्षणः अवस्थात्रय निर्मुक्तस्त्ववस्त्वा साक्षिधुर्यकः पञ्चभूतादिदूरस्थः प्रत्यगेकरसोऽव्ययः षट्चक्रान्तर्गतोल्लासी षट्विकार विवर्जितः विज्ञानघन सम्पूर्णो वीणावादन तत्परः नीराहाकार गौराङ्गो महालावण्यवारिधिः पराभिचार शमन षड्द्वोपरि संस्थितः सुषुम्नामार्ग सञ्चारी बिसदन्तुनिभाकृतिः पिनाकलिङ्गरूपश्रीर्मङ्गलावयवोज्ज्वलः क्षेत्राधिपस्सु संवेद्य श्रीप्रदो विभवप्रदः सर्ववश्यकरः सर्वदोषः पुत्रपौत्रदः तैलदीपप्रियस्तैलपक्वान्नप्रीतमानसः तैलाभिषेकसन्तुष्टस्तिलभक्षणतत्परः आपातकनिकामुक्ता भूषा शतमनोहरः शाणोल्लीडमनिश्रेणी रम्याङ्घ्रिनकमण्डलः मणिमञ्जीरकिरणकिञ्जल्गितपदाम्बुजः
अपस्मारोपरिन्यस्तसव्यपादसरोरुहः कन्दर्पदूनापजङ्गो गुल्पो दञ्चित नूपुरः करिहस्तोपमेयोरुरादर्शोज्ज्वलजानुभृत् विषङ्कटकटिन्यस्तवाचालमणिमेखलः आवर्तनाभिरोमाळिवळिमत्पल्लवोदरः मुक्ताहारलसत्तुङ्गविपुलोरस्करञ्जितः वीरासनसमासीनो वीणापुस्तोल्लसत्करः अक्षमालालसत्पाणिश्चिन्मुद्रितकराम्बुजः माणिक्यकङ्कणोल्लासिकराम्बुजविराजितः अनर्घरत्नग्रैवेदविलसत्कम्भुकन्धरः अनागलितसादृश्यचिपुकश्रीविराजितः मुग्धस्मितपरीपाकप्रकाशितरथाङ्कुरः चारुचाम्पेयपुष्पाभनासिकापुटरञ्जितः वरवज्रशिलादर्शपरिभाविकपोलभूः कर्णद्वयोल्लसद्दिव्यमणिकुण्डलमण्डितः करुणालहरिपूर्णकर्णान्तायतलोचनः अर्धचन्द्राभनिटिलपाटीरतिलकोज्ज्वलः चारुचामीकराकारजडाचर्चितचन्दनः कैलाशशिखरस्पर्धीकमनीरनिजाकृतिः श्रीदक्षिणामूर्तिसहस्रनामस्तोत्रम् सम्पूर्णम्। श्रीदक्षिणामूर्तिपञ्चरत्नस्तोत्रम् मत्तरोगशिरोपरिस्थितनृत्यमानपदाम्बुजम् भक्तचिन्तितसिद्धिकालविचक्षणम् कमलेक्षणम् भुक्तिमुक्तिफलप्रदम् भुवि पद्मजाच्युतपूजितम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् वित्ततप्रियमर्चितम् कृतकृशातीव्रतपोव्रतैः मुक्तिकामिभिराश्रितैर्मुहुर्मुनिभिर्दृढमानसैः मुक्तितम् निजपादपङ्कजसक्तमानसयोगिनाम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् कृत्तदक्षमकादिपम् वरवीरभद्रगणेन वै यक्षराक्षसमर्त्यकिन्नरदेवपन्नगवन्दितम् रत्नभुक्कननाथभृद्भ्रमराचिताङ्घ्रिसरोरुहम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् नक्तनाथकलाधरम् नखजापयोधरमण्डलम् लिप्तचन्दनपङ्ककुङ्कुममुद्धृतामलविग्रहम् शक्तिमन्दमशेषसृष्टिविदानके सकलम् प्रभुम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् रक्तनीरजतुल्यपादपयोजसत्मणिनूपुरम् बन्धनत्रयभेदपेशलपङ्कजाक्षशिलीमुखम् हेमशैलचरासनम् पृथुशिञ्चिनीकृतदक्षकम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् यः पठेच्च दिने दिनेस्तव पञ्चरत्नमुमापतेः पुरातले मया कृतम् निखिलागममूलमगानलम् तस्य पुत्रकळत्रमित्रधनानि सन्त कृपाफलात् ते मगेश्वर शङ्कराखिल विश्वनायक शाश्वत। श्रीदक्षिणामूर्तिस्तोत्रम् अपासकानां यदुपासनीयम् उपात्तवासं वटशाखिमूले तद्दामदाक्षिण्यजुषास्वमूर्त्या जागर्तु चित्ते मम बोधरूपम् अद्राक्षमक्षीणदयानिधानम् आचार्यमाद्यं वटमूलभागे
मौनेन मन्दस्मितभूषितेन मगर्षिलोहकस्य तमोनुदन्तम् विद्रावितसेटतमोगणेन मुद्राविशेषेण मुहुर्मुनीनां निरस्य मायां दयया विधत्ते देवो महांस्तत्त्वमसीति बोधम् अपारकारुण्यसुधातरङ्गैः अपाङ्गपातैरवलोकयन्तम् कठोरसंसारनिदाघतप्तान् मुनीनहं नौमि गुरुं गुरूणां ममाद्य देवो वटमूलवासी कृपा विशेषात् कृतसन्निधानः ओंकाररूपमुपदिश्य विद्याम् आविद्यकध्वान्तमपाकरोतु कलाभिरिन्दोरिव कल्पिताङ्गम् मुक्ताकलापैरिव बद्धमूर्तिम् आलोकये देशिकमप्रमेयम् अनाद्य विद्या तिमिरप्रभातम् स्वदक्षजानुस्थितवामपादम् पादोदरालङ्कृतयोगपट्टम् अपस्पृतेराहितपादमङ्गे प्रणौमि देवं प्रणिधानवन्तम् तत्त्वार्थमन्ते वसतः मृषीणां युवापि यः सन्नुपदेष्टुमीष्टे प्रणौमि तं प्राक्तनपुण्यजालैः आचार्यमाश्चर्यगुणाधिवासाम् एकेन मुद्रां परशुं करेण करेण चान्येन मृगं दधानः स्वजानुविन्यस्तकरः पुरस्तात् आचार्यचूडामणिराविरस्तु आलेपवन्तं मदनाङ्गभूत्या शार्दूलकृत्या परिधानवन्तम् आलोकये कञ्चन देशिकेन्द्रम् अज्ञानवाराकरबाढवाग्निम् चारुस्मितं सोमकलावतंसं वीणाधरं व्यक्तजटाकलापम् उपासते केचन योगिनस्त्वाम् उपात्तनादानुभवप्रमोदम् उपासतेयं मुनयः शुकाद्याः निराशिषो निर्ममताधिवासाः तं दक्षिणामूर्तितनुं महेशम् उपास्महे मोहमहार्तिशान्त्यै कान्त्या निन्दितकुन्दकन्दळवपुर्ण्यग्रोधमूले वसत् कारुण्यामृतवारिभिर्मुनिजनं सम्भापयन् वीक्षितैः मोहध्वान्तविभेदनं विरचयन् बोधेन तत्तादृशा देवस्तत्त्वमसीति बोधयतु मां मुद्रावता पाणिना अगौरगात्रैरललाटनेत्रैः अशान्तवेषैरभुजङ्गभूषैः अबोधमुद्रैरणपास्तनिद्रैः अपूर्णकामैरमरेरलन्नः दैवतानि कति सन्ति चावनौ नैव तानि मनसो मतानि मे दीक्षितं जडधियामनुग्रहे दक्षिणाभिमुखमेव दैवतम् मुदिताय मुग्धशशिनावतं सिने भसितावले परमणीयमूर्तये जगदीन्द्रजालरचनापटीयसे महसे नमोऽस्तु वटमूलवासिने व्याळम्बिनीभिः पदितो जटाभिः कलावशेषेण कलाधरेण
पश्यल्ललाटेन मुखेन्दुना च प्रकाशते चेतसि निर्मलानाम् उपासकानाम् त्वमुपासहायः पूर्णेन्दुभावं प्रकटीकरोषि उदद्यते दर्शनमात्रतो मे द्रवत्यहो मानस चन्द्रकान्तः यस्ते प्रसन्नमनुसन्दधानः मूर्तिं मुदा मुग्धशशाङ्कमौळेः ऐश्वर्यमायुर्लभते च विद्याम् अन्ते च वेदान्तमहारहस्यम्।